श्री श्रीमहालक्ष्मी अष्टकं नमस्तेस्तु महामाये श्रीपीठ श्रीपीठसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्तेस्तु महामाये श्रीपीठ श्रीपीठसुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपा हरे देवी महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे कोलासुरभयङ्करि सर्वपाप हरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि सर्वदुःख हरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करे सर्वदुःख हरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मि नमोस्तु ते सिद्धिबुद्धिप्रदे देवी भुक्तिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्मं महारौद्रा महाशक्ति महोदरे महापाप हरे देवी महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्मं महारौद्रे महाशक्ति महोदरे महापाप हरे देवि महालक्ष्मी नमोस्तु ते पद्मासनस्थिते देवी परब्रह्मास्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तुते ते पद्मासनस्थिते देवी परब्रह्मास्वरूपिणी परमेशी जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरधरे देवी नानालङ्कारभूषिते जगत्स्तिते जगन्माता महालक्ष्मी नमोस्तु ते श्वेताम्बरदरे देवी नानालङ्कारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोस्तु ते महालक्षष्टकं स्तोत्रं यः पठेद्भक्तिमान्नरः सर्वसिद्धिमावोप्नोति राज्यं प्राप्नोति सर्वदा महालक्षष्टकं स्तोत्रं ய் பட்டேத் வக்திமரி மாவோப்னோராஜ் பிராணோதி பட்டே நம் மகாவினாசனம் யம் தனதவிக்களே நம்ம மாப்பலம் ய் பட்டே நம் தனதானிய சமன்வி त्रिकालं यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मीभवे नित्यं प्रसन्नं वरदाशुभं त्रिकालं यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मीभवे नित्यं प्रसन्ना वरदाशुभं नमस्ते स्तु महामाये श्रीपीठसुरपूजिते शंखचक्र हस्ते महालक्ष्मी नमोस्तुते नमस्ते भयंकरे सर्व पापा हरे देवी महालक्ष्मी नमोस्तुते दुष्ट सर्वुष्ट सर्व सर्वुख हरे देवी महालक्ष्मी नमोस्तुते सिद्धि देवि भुक्तिमुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवि महालक्ष्मी नमोस्तु ते आद्यन्तरहिते देवि आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोस्तु ते स्थूलसूक्ष्मं महारौद्रे महाशक्ति महोदरे महापाप देवी महालक्ष्मी नमोस्तुते पद्मासनस्तिते देवी रूपिणी पर जगन्माता महालक्ष्मी नमोस्तुते श्वेतांबरधरे देवी नालूषिते जगस्तिते जगन्माता महालक्ष्मी नमोस्तुते महा स्तोत्रं यः यठे भक्तिमान नरः सर्वसिद्धिमावप्नोति राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं महापापाविनाशनं द्विकालं यः पटे नित्यं धनधान्यसमन्वितः त्रिकालं यः पटे नित्यं महाशत्रुविनाशनं महालक्ष्मीभवे नित्यं शुभम्